श्रीगुरुभ्यो नमः। परिभाषेन्दुशेखरस्य ग्रन्थस्य निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषायाम् इदानीं तृतीयम् अधिवेशनं, तृतीयं पाठनम्। अनया च स्वस्वनिमित्तसन्निधापितानाम् अलोन्त्यस्य इत्यादीनां समावेशः एव न बाध्यबाधकभावः विरोधाभावात्। तत्र विधिसूत्राणि सन्ति। विधिसूत्रे आचार्यपाणिनिना तत्र तत्र बहुविधानि निमित्तानि कल्पितानि। तत्तत् निमित्तानुरोधेन बहूनां परिभाषासूत्राणाम् अथवा नियम परिभाषासूत्राणां तत्र तत्र प्रवृत्तिः भवति। किं निमित्तम् इत्युक्ते पश्यन्तु, विधिसूत्रेषु यदि सप्तमी निर्दिश्यते तर्हि सप्तमी निर्देशः एकं निमित्तं। यदि सप्तमी अस्ति तर्हि तत् निमित्तं सप्तमी निर्देशरूपनिमित्तं किं करोति, तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषाम् आक्षिपति। तद्वत् सूत्रे विधिसूत्रे यदि षष्ठी विद्यते तर्हि सा षष्ठी तत् षष्ठी निर्देशरूपं निमित्तं किं करोति इत्युक्ते अलोन्त्यस्य इति परिभाषां सन्निधापयति। तद्वत् पूर्वत्र एकं निर्दिश्य ततः परं यदि उद्देश्यं निर्दिश्यते तदानीम् आदेः परस्य इति तादृशं किञ्चित् सन्निधाप्यते। विधिसूत्रेषु यदि अनेके अल्वर्णाः विधेयकोटौ इत्युक्ते आदेशकोटौ यदि अनेके वर्णाः भवेयुः तर्हि आदेशनिष्ठ अनेकाल्त्वं विद्यते किल, तत् अनेकाल्त्वरूपं निमित्तम् अनेकाल् सित् सर्वस्य इति परिभाषाम् आक्षिपति उपकर्तुं। तद्वत् आदेशे यदि शित्करणं विद्यते, शित् विद्यते तर्हि तत् शित् रूपनिमित्तम् अनेकाल् शित् सर्वस्य इति तत्सूत्रम् आक्षिपति। एवं च यद्यपि आपाततः यदि पश्यामः एकं निमित्तम् एकम् उद्देश्यम् एकं विधेयम् इति सामान्यतया विधिसूत्रं पठित्वा सामान्यतया वयम् अवगच्छामः, परन्तु तदेव पर्याप्तमिति न। सः उद्देश्ये किञ्चित् चिह्नं कृतवान्, विधेये किञ्चित् चिह्नं, निमित्ते किञ्चित् चिह्नं, तत्तत् चिह्नानुरोधेन तत्तत् परिभाषासूत्रादिकम् अत्र उपतिष्ठते। तदनन्तरं तैः सूत्रैः उपकारः क्रियते। एवमस्ति स्थितिः। एवञ्च एतानि सर्वाण्यपि पाणिनिकर्तृकाणि परिभाषासूत्राणि। अलोन्त्यस्य परिभाषासूत्रम्, अनेकाल् शित् सर्वस्य परिभाषासूत्रम्, आदेः परस्य परिभाषासूत्रं, निर्दिश्यमानस्य आदेशाः भवन्ति इति तावत् परिभाषावचनं न तु पाणिनिना कृतं, प्राचीनव्याकरणे आसीत् अस्ति। तर्हि यदि कदाचित् उभयोः इत्युक्ते पश्यन्तु, यदि विधिसूत्रे उद्देश्यं षष्ठ्यन्तं विद्यते तर्हि उद्देश्ये विद्यमानानां सर्वेषामपि वर्णानां स्थाने अयम् आदेशः न भवति, तत्र विद्यमान अन्त्यस्य एव स्थाने इति किं भवति, अलोन्त्यस्य इति सूत्रं वदति। निर्दिश्यमानस्य इति परिभाषा किं वदति इत्युक्ते तस्मिन् सूत्रे यत् निर्दिष्टं तस्य एव स्थाने भवति इति वदति। तर्हि उभयोः परस्परं विरोधः वा? अलोन्त्यस्य इति सूत्रं तावत् यतः षष्ठी विद्यते अतः तदन्त्यस्य एव स्थाने इकारान्तस्य धातोः इयम् आदेशः इत्युक्ते
सूत्रे युवोः इति केवलम् इकारः निर्दिष्टः। येन विधिस्तदन्तस्य इति सूत्रेण अस्माभिः किं कृतम्? इकारान्तं स्वीकृतम्। तदनन्तरं तावत् अलोन्त्यस्य इत्यनेन इकारान्तस्य अन्त्यस्य स्थाने इति अलोन्त्यस्य इति सूत्रस्य अर्थः। इकारान्तस्य अन्त्यः कः भवितुमर्हति? इकारः एव भवेत्। अयमेव इकारः निर्दिश्यमानस्य आदेशः भवन्ति इति सूत्रेण कथम् उच्यते इत्युक्ते सः अन्त्यः वा न वा न जाने, अपि तु यदि सः निर्दिश्यमानः तर्हि तस्यैव स्थाने इति भवति। तर्हि निर्दिश्यमानत्वेन पश्यति इकारं तावत् इकारम् उद्देश्यं निर्दिश्यमानत्वेन पश्यति, निर्दिश्यमानस्य आदेशः भवन्ति इति परिभाषा। इकारम् उद्देश्यम् अन्त्यत्वेन पश्यति अलोन्त्यस्य इति सूत्रम्। तर्हि उभयोः बाध्यबाधकभावः विद्यते वा? यतः एक एव इकारः प्रकारान्तरेण दृश्यते इति कारणात्, आश्रियते इति कारणात् बाध्यबाधकभावः विद्यते वा? अथवा अन्यत् चिन्तयन्तु। युवोः इति निर्देशः इकारान्तः धातुः। यः इकारान्तः धातुः तत्र अनेके इकाराः सन्ति। पूर्वत्रापि इकारः, पूर्वत्र इकारः, मध्ये इकारः, अन्ते इकारः। यदि त्रयः इकाराः कृत्वा चिन्तयाहं वदामि, यदि बहवः इकाराः भवेयुः तर्हि सर्वेपि इकाराः निर्दिष्टाः इति कृत्वा सर्वस्यापि इकारस्य स्थाने आदेशः भवति वा? यतः अलोन्त्यस्य इत्यस्य बाधिका सा परिभाषा, निर्दिश्यमानपरिभाषा। तर्हि अन्त्यस्य इति न निर्दिश्यमानस्य इकारस्य यस्य कस्यापि स्थाने भवेत् अथवा सर्वस्यापि स्थाने भवेत् इत्येवं वक्तव्यं वा इति अनेके विकल्पाः भवन्ति। तदानीं वदति न एतयोः इत्युक्ते अलोन्त्यस्य इति एतादृशपरिभाषासूत्राणां निर्दिश्यमानस्य इति अस्याः परिभाषायाश्च उभयोः परस्परं बाध्यबाधकभावः न, अपि तु निर्दिश्यमानस्य इति परिभाषया सह एतेषां सूत्राणां समावेशः भवति। तर्हि कथं मिलित्वा कथम् अर्थः वर्णनीयः इत्युक्ते अतिष्ठुधातुभ्रुवोः इत्येव स्वीकुर्मः। युवोः इति श्रूयते सूत्रे, तर्हि इकारस्य उकारस्य इति अर्थः। वयं तावत् इकारस्य इति एकं स्वीकुर्मः। इकारस्य धातोः इति अस्ति, तर्हि तदनन्तरम् इकारान्तस्य धातोः इति एनविधिः सूत्रेण प्राप्यते। तदनन्तरम् इकारान्तस्य धातोः अन्त्यस्य निर्दिश्यमानस्य इति आगच्छति। तर्हि इकारान्तस्य धातोः निर्दिश्यमानस्य अन्त्यस्य स्थाने इत्युक्ते एकस्य एव निर्दिश्यमानत्वमपि स्यात्, एकस्य एव अन्त्यत्वमपि स्यात्। इत्युक्ते अन्ते विद्यमानः इकारः एव निर्दिश्यमानोऽपि अस्ति, अन्त्योऽपि अस्ति। ततः पूर्वत्र यदि बहवः इकाराः भवेयुः कदाचित्, ते सर्वेपि यद्यपि निर्दिश्यमानाः तथापि अन्त्याः न सन्ति इति कारणात् तेषां न भवेत् इयम् आदेशः इति एवं रीत्या अस्माभिः वक्तव्यम्। अनया च स्वस्वनिमित्तसन्निधापितानां, स्वस्वनिमित्तमित्युक्ते विधिसूत्रेषु विद्यमानानि निमित्तानि, चिह्नानि। कानि चिह्नानि? सप्तमीनिर्देशः, षष्ठीनिर्देशः, तद्वत् आदेशस्य आदेशनिष्ठम् अनेकाल्त्वम्, आदेशनिष्ठं शित्वम् इत्येतत् सर्वं निमित्तं। स्वस्वनिमित्तसन्निधापितानाम् अलोन्त्यस्य इत्यादीनां समावेशः अनया सह, अनया परिभाषया सह। न बाध्यबाधकभावः। किमर्थं बाध्यबाधकविरोधाभावात्? अनयोः परस्परं विरोधः नास्ति किल। यदि एकस्य अन्त्यत्वं विद्यते तर्हि तस्य निर्दिश्यमानत्वं नास्ति, यदि निर्दिश्यमानत्वं तर्हि अन्त्यत्वं न घटते इति न। अन्ततो गत्वा एकस्य वर्णस्य निर्दिश्यमानत्वं तद्वत् अन्त्यत्वमपि विद्यते। अतः परस्परं बाध्यबाधकभावः इत्युक्ते एकः बाधकः अन्यः बाध्यः इत्युक्ते यदा एकः प्रवर्तते तदानीम् अन्यः नैव प्रवर्तते, यदा प्रथमः प्रवर्तते तदानीं द्वितीयः नैव प्रवर्तितुं शक्नोति इति एवं रीत्या परस्परं बाध्यबाधकभावः नास्ति इति कारणात् उभयोः समावेशः एव, मिलित्वा एव। यथा वा सामान्यविशेषयोः तावत् बहुत्र तावत् अस्माकं सम्प्रदाये समावेशः दृश्यते, तद्वत् बाध्यबाधकभावः अवश्यं स्यात् इति न।
बाध्यबाधकभावं विना सामान्यनिर्दिष्टस्य विशेषनिर्दिष्टस्य च मध्ये तत्र समन्वयः कदाचित् बहुत्र भवति विरोधाभावात् नाप्येतयोः अङ्गाङ्गिभावः अथवा एवं वदामः निर्दिश्यमानस्य आदेशाः इति परिभाषां प्रति अलोन्त्यस्य इति परिभाषा तावत् अङ्गभूता विद्यते अथवा अलोन्त्यस्य इति परिभाषायाः निर्दिश्यमानपरिभाषा अङ्गं भवति इत्येवं वक्तुं शक्नुमः वा न तथापि न वक्तुं शक्यते किं कारणं परिभाषाः सर्वाः अपि किमर्थाः सन्ति इत्युक्ते विधिम् उपकर्तुमेव एताः सन्ति एवञ्च विधिं प्रति एतेषां सर्वेषामपि शेषभूतत्वम् अङ्गत्वम् अङ्गानां मध्ये परस्परम् अङ्गाङ्गिभावः न भवति प्रधानं तावत् यं कञ्चित् प्रति इतरे सर्वेपि अङ्गानि भवितुमर्हति अङ्गानां मध्ये परस्परम् अङ्गाङ्गिभावः नास्ति इति कारणात् उभयोः अपि परस्परम् अङ्गाङ्गिभावः नास्ति अपि तु एतदुभयं विधिसूत्रं प्रति अङ्गं नाप्येतयोः अङ्गाङ्गिभावः उभयोरपि परार्थत्वेन तदयोगात् अनेकाल्शित् सर्वस्य इति सूत्रे सर्वश्च एतत् परिभाषा बोधितः एव गृह्यते इदानीम् अनेकाल्शित् सर्वस्य इति विद्यते यः अनेकाल् सः सर्वस्य भवति इत्युक्ते सर्वः नाम कः इत्युक्ते सूत्रे निर्दिष्टः सर्वः इति स्वीकर्तव्यं सूत्रे यः निर्दिष्टः तादृश सर्वस्य एवञ्च तत्र सर्वशब्देन निर्दिश्यमानः एव गृह्यते अनेकाल्शित् सर्वस्य इति सूत्रे सर्वश्च एतत् परिभाषा बोधितः एव गृह्यते समाप्तं ततः परं यत्तु आदेः परस्य अलोन्त्यस्य इत्येतावेव तद्बाधकौ इति न उदस्था इति सूत्रविषये अस्याः पादःपति इति सूत्रे भाष्ये सञ्चारितत्वात् तदनन्तरम् अन्यः कश्चन ननु आदेः परस्य इति सूत्रं यत्र प्रवर्तते आदेः परस्य इति सूत्रस्य यत्र सञ्चारः यः विषयः अस्ति तस्मिन् सन्दर्भे निर्दिश्यमानस्य इति परिभाषा न प्रवर्तते तद्वत् अलोन्त्यस्य इति सूत्रस्य यः विषयः तत्र निर्दिश्यमानपरिभाषा न प्रवर्तते इति केचन वदन्ति तत् असाधु इति वदति किं कारणम् इत्युक्ते भाष्ये आदेः परस्य इति सूत्रस्य यः विषयः तस्मिन् विषये निर्दिश्यमानपरिभाषायाः सञ्चारः प्रदर्शितः अलोन्त्यस्य इति सूत्रस्य यः विषयः तस्मिन् सूत्रे तस्मिन् विषये निर्दिश्यमानपरिभाषायाः सञ्चारः प्रदर्शितः एवं च एतौ उभौ अपि अलोन्त्यस्य इति सूत्रं तद्वत् आदेः परस्य इति सूत्रम् इति एतौ उभौ अपि निर्दिश्यमानस्य परिभाषायाः बाधकौ इति न इति वदति यत्तु आदेः परस्य अलोन्त्यस्य इत्येतौ एव एतौ तद्बाधकौ प्रथमं तावत् सा तावत् एतेषां बाधिका इति उक्तं तदनन्तरं तावत् एतौ तस्याः बाधकौ इति तदपि न इति आदेः परस्य अलोन्त्यस्य इत्येतौ एव तद्बाधकौ इति तन्न किं कारणम् उदस्था इति सूत्रविषये अस्याः पादःपति इति सूत्रे भाष्ये सञ्चारितत्वात् पादःपति इति सूत्रं तत्र तस्मिन् सूत्रे भाष्ये उदस्तास्तम्भोः इति सूत्रविषये अस्याः सञ्चारितत्वात् इयं परिभाषा सञ्चारिता तत् इतः पूर्वमेव उक्तम् उदस्तात् इति विद्यते वस्तुतः उदस्तात् इति सूत्रम् इति तत् लक्ष्यं तावत् कस्य विषयः इत्युक्ते इति पृष्टे आदेः परस्य इत्यस्य विषयः परस्य यद्विहितं तत्तस्य आदेः बोध्यम् उदः इति पञ्चमी विभक्तिः विद्यते तस्मादित्युत्तरस्य तर्हि उदः उत्तरस्य उत् इत्येतस्मात् परत्र विद्यमानस्य स्था धातुः तत्र स्थास्तम्भोः इति षष्ठीनिर्देशः एवञ्च उदः परत्र विद्यमानस्य स्था धातोः स्थाने पूर्वसवर्णम् आदेशः इत्युक्ते स्था इति षष्ठीनिर्दिष्टं विद्यते इति कारणात् स्था इत्यत्र विद्यमानस्य अन्त्यस्य आकारस्य स्थाने पूर्वसवर्णं प्रथमतः प्रवृत्तं केन सूत्रेण अलोन्त्यस्य इति सूत्रेण तत् सूत्रं बाधित्वा आदेः परस्य इति सूत्रम् आगच्छति न सामान्यतया स्था धातोः पूर्वसवर्णं न विहितम् अत्र
परन्तु कथं केन प्रकारेण पूर्वसवर्णं विहितम् इति पृष्टे उदः परत्र विद्यमानस्य स्था धातुः इति पूर्वनिमित्तं किञ्चित् निर्दिश्य तस्मात् परत्र विद्यमानस्य इति एतादृशरीत्या उक्तत्वात् परस्य यद्विहितं परस्य विहितम् इत्युक्ते उदः परत्र विद्यमानस्य शुद्धस्य स्था धातोः न उदः परत्र विद्यमानस्य स्था धातोः इति उक्तत्वात् परस्य यत् विहितं तत्तस्य आदेः बोध्यम् इति नियमं करोति। तेन सकारस्य किं प्राप्तं पूर्वसवर्णं प्राप्तं तदेव उत्थानम् इत्यादिषु अस्माभिः दृष्टम् उदुस्थानम् उत्थानम् इति दृष्टम्। एवञ्च तद्वत् किम् उद् अस्थात् इत्यत्रापि यदागमपरिभाषया यदि इदानीं कः वादः इत्युक्ते आदेयः परस्य इति सूत्रस्य यः विषयः तत्र निर्दिश्यमानपरिभाषायाः बाधिका भवति आदेयः परस्य इति सूत्रम् इति एकः वादः। तस्य निराकरणम् अस्माभिः क्रियते। यदि एवं रीत्या आदेयः परस्य इति सूत्रं तावत् निर्दिश्यमानपरिभाषायाः बाधकं स्यात् तर्हि उद् अस्थात् इत्यत्र निर्दिश्यमानपरिभाषा न आगच्छेत्। किं कारणं तत्र आदेयः परस्य इत्यस्य विषयः सः उदस्तास्तम्भोः पूर्वस्य इति सूत्रेण पूर्वसवर्णं विधीयते तदानीम् आदेयः परस्य इति तावत् उपकरोति। उदस्तास्तम्भोः पूर्वम् इति पूर्वस्य इति सूत्रम् उपकरोति तद्वारा तस्य विषयः कः भवति इदानीम् उद् अस्थात् इति। तत्र निर्दिश्यमानपरिभाषा यदि अनेन बाध्यते तर्हि उद् अस्थात् इत्यत्र अवश्यं पूर्वसवर्णं स्यात्। अतः इयमपि तस्याः बाधिका इत्युक्ते इयम् इत्युक्ते आदेयः परस्य इति सूत्रं तस्याः बाधकम् इत्यपि न वक्तव्यम्। आदेयः परस्य अलोन्त्यस्य इत्येतावेव तद्बाधकौ इति तन्न उदस्था इति सूत्रविषये अस्याः पादः पति इति सूत्रे भाष्ये सञ्चारितत्वात् नाप्येतयोः इयं बाधिका। तदनन्तरम् एतयोः इयं बाधिका अनयोः सूत्रयोः अलोन्त्यस्य इति सूत्रस्य आदेयः परस्य इति अस्य सूत्रद्वयस्य सा निर्दिश्यमानपरिभाषा बाधिका। इत्युक्ते किं भवति सर्वत्र सूत्रे निर्दिश्यमानः किं कारणम् इत्युक्ते आदेशः निर्दिश्यते एव सूत्रे। आदेशनिर्देशं विना विधिसूत्रमेव न भवेत्। शिव उद्देश्यं तावत् अवश्यं निर्दिश्यते एव। उद्देश्य निर्देशं विना विधिसूत्रं किमपि नास्ति। तर्हि सर्वत्र निर्दिश्यमानपरिभाषा एव प्रवर्तते। सा परिभाषा तावत् अलोन्त्यस्य इति सूत्रं बाधते आदेयः परस्य इति सूत्रम् अपि बाधते इति यदि अङ्गीकुर्मः तर्हि अलोन्त्यस्य इति सूत्रस्य आदेयः परस्य इति सूत्रस्य च विषयः एव न भवेत्। किं कारणम् अजिष्णुधातुभ्रुवां युवोः इति स्वीकरोतु। तत्र युवोः इति निर्दिष्टं विद्यते इकारस्य उकारस्य इति निर्देशः अस्ति। एवञ्च तत्र अलोन्त्यस्य इति न भवति इत्युक्ते धातोः इकारस्य इत्येव सूत्रस्य अर्थः स्यात्। इकारान्तस्य धातोः इति अर्थः न स्यात्। धातोः इकारस्य इत्युक्ते कः क्लेशः धातोः आदौ विद्यमानस्य इकारस्यापि इयङादेशः स्यात्। सूत्रं निर्विषयं स्यात्। किं सूत्रम् अलोन्त्यस्य सूत्रं निर्विषयं स्यात् इति एकः विषयः। तस्य तत्र अचिष्णुधातुभ्रुवाम् इत्यादि विधिसूत्राणाम् अर्थः अपि अभीष्टः अर्थः न फलति। तत्र सर्वत्र किं भवति इवोः इत्युक्ते इकारान्तस्य धातोः इति न अर्थः। निर्दिश्यमानस्य धातोः अवयवीभूतस्य निर्दिश्यमानस्य इकारस्य इत्येवमेव अर्थः वर्णनीयः स्यात्। अतः तदपि न। आदेयः परस्य इत्यत्रापि एवमेव। तत्र उदस्थास्तम्भोः पूर्वस्य इत्युक्ते स्था इति निर्दिष्टम्। एवञ्च सम्पूर्णस्य निर्दिष्टस्य स्था इत्यस्य स्थाने एव पूर्वसवर्णम् इत्युक्ते अनिष्टमपि स्यात्। सम्पूर्णस्य स्था इत्यस्य स्थाने यदि पूर्वसवर्णं तर्हि उत्थानम् इत्यत्र स्था इत्यस्य श्रवणमेव न स्यात्। अतः एतत् सूत्रद्वयं निर्विषयं स्यात् इष्टमपि न सिद्ध्यति इति कारणात् निर्दिश्यमानपरिभाषया एतदुभयं बाध्यते इत्यपि नापि एतयोः इयं बाधिका एतयोः निर्विषयत्वप्रसङ्गात् इति
तिविंशतेः इति सूत्रे कैयटः एवं कैयटः ब्रवीति। अकज् विषये तु नायं न्यायः स्थानिवद्भावेन इव तन्मध्यपतितन्यायेन तद्बुद्ध्या एव कार्यजननात्। अकज् विषये इदानीम् अकच् अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति विद्यते। अकच् तावत् कुत्र विद्यते? टेः प्राक् भवति। तादृश अकच् विषये निर्दिश्यमानस्य एव आदेशाः भवन्ति इति एतत् न भवति। किं कारणम् इत्युक्ते स्थानिवद्भावेन इव तन्मध्यपतितन्यायेन तद्बुद्ध्या एव कार्यजननात्। अकच् विशिष्टं विद्यते किल, तत्र तन्मध्यपतितः तद्ग्रहणेन गृह्यते इति कारणात् इति न्यायेन अकच् कुत्र प्रवर्तते? समुदाये विद्यमानस्य टेः पूर्वत्र प्रवर्तते। सर्वक इति विद्यते। तर्हि इदानीं सर्व एव सर्वकः इति विद्यते। सर्व इति शब्दस्य सर्वनामसंज्ञा अस्ति। सर्वादीनि सर्वनामानि इति विद्यते। निर्दिश्यमानस्य एव कार्यं भवति इत्युक्ते सर्वनामसंज्ञा सर्व इत्यस्य एव भवति। सर्वक इति अकज् विशिष्टस्य सर्वनामसंज्ञा न भवति। सर्वनामसंज्ञाप्रयुक्तकार्याणि न भवन्ति इत्युक्ते अनिष्टं भवेत्। अतः किं वदति? अकच् विषये नायं न्यायः निर्दिश्यमानस्य एव आदेशाः भवन्ति इति अयं न्यायः न भवति। किं कारणम् इत्युक्ते तत्र अकच् कुत्र आगतः इत्युक्ते तन्मध्यपतितः। सर्व इत्यत्र वकार अकारयोः मध्ये अकच् प्रविष्टः, एवञ्च तन्मध्यपतितः। तद्ग्रहणेन सर्वग्रहणेन अयमपि गृह्यते। सर्व इति शब्दग्रहणेन सर्वशब्दोऽपि ग्राह्यः, सर्वक इति शब्दोऽपि ग्राह्यः। अतः अकच् विषये अनया परिभाषया बाधः न भवति इति प्रतिपादयति। अकच् विषये तु नायं न्यायः स्थानिवद्भावेन इव। स्थानिवदादेशो नल्विधौ इत्यत्र यथा वा आदेशे स्थानिवद्भावः, स्थानिवद्भावेन किञ्चित् कार्यम् अस्माभिः बहुत्र क्रियते, तद्वत् तन्मध्यपतितन्यायेन अत्रापि कर्तव्यम्। इयं च अवयवषष्ठीविषयेऽपि। इदानीं पश्यन्तु, निर्दिश्यमानस्य आदेशाः भवन्ति इति आदेशशब्दः अस्ति। एवञ्च आदेशः कस्य भवति इति प्रश्ने निर्दिश्यमानस्य एव भवति इति उत्तरम् अनया परिभाषया सिद्ध्यति। आदेशः कस्य स्थाने भवति इत्युक्ते निर्दिश्यमानस्य इति उत्तरम् इति चेत् निर्दिश्यमानस्य नाम निर्दिश्यमानं किं विभक्त्यन्तं स्यात् इत्युक्ते स्थानषष्ठी विभक्त्यन्तं स्यात्। एवञ्च किम् आयातं? यत्र स्थानषष्ठी यः कश्चन स्थानषष्ठ्यन्तत्वेन निर्दिष्टः तस्य एव स्थाने आदेशाः भवन्ति। उदाहरणार्थम् अचिष्णुधातुब्रुवां युवोः इत्यत्र युवोः इति षष्ठी, सा का षष्ठी इत्युक्ते स्थानषष्ठी। स्थानषष्ठी नाम का? इकारस्य स्थाने उवङ्, उकारस्य स्थाने इकारस्य स्थाने इयङ्, उकारस्य स्थाने उवङ् इति एतादृशरीत्या अर्थः वर्णनीयः। अयं स्थानषष्ठी इत्युच्यते। अर्थात् पाणिनि तत्र स्थानी इति यः अभिप्रेतः तत्र षष्ठी विभक्तिः स्यात्। यत्र स्थानषष्ठी श्रूयते तत्र सः एव स्थानी स्यात् इत्येवम् अस्माभिः स्वीकर्तव्यम्। एवञ्च निर्दिश्यमानस्य आदेशाः भवन्ति इत्यत्र आदेशविषये यः निर्दिष्टः स एव ग्राह्यः इति परिभाषया सिद्ध्यति इति कारणात् या षष्ठी तावत् स्थानषष्ठी विद्यते तत्र एव इयं परिभाषा प्रवर्तते। यत्र तावत् अवयवषष्ठी विद्यते तत्र इयं परिभाषा न प्रवर्तते इति केचन चिन्तयन्ति स्म। तथा न इति तद्वदति। इयं च अवयवषष्ठीविषयेऽपि यः निर्दिष्टः तस्य एव अवयवीभूतस्य निर्दिश्यमानस्य सकारस्य स्थाने आदेशः इत्येवं रीत्या एव वक्तव्यम्। अत एव तदोस्सः सौ अनन्त्ययोः इति सत्वम् अतिस्यः इत्यत्र उपसर्गतकारस्य न। इदानीं तदोस्सस्सावनन्त्ययोः इति सूत्रेण तकार दकारयोः किं भवति इत्युक्ते सत्वं भवति। उदाहरणं किं? तद् शब्दः तत्र पश्यन्तु, तद् दकारान्तः पुल्लिङ्गः तद् शब्दः, तद् सु औजस् इति सु,
तत्र स अवशिष्यते तद् स इदानीं त्यदादीनाम् अहा इत्यनेन तद् इत्यत्र दकारस्य अत्वं भवति ता आ इति अतो गुणे इति पररूपं तकारोत्र अकारस्य इदानीम् आगतस्य अकारस्य तु उभयोः मध्ये पररूपं तर्हि ता इति भवति। इदानीं तदो सस्सौ अनन्त्ययोः इति विद्यते। इदानीं सौ इत्युक्ते सुप्रत्ययः अन्ते विद्यते। तदानीं तदोः सः तकारस्य तद्वत् दकारस्य इति उभयोः सः सकारः आदेशः। कदा इत्युक्ते अनन्त्ययोः। अयं तकारः अन्त्यः न स्यात्, तद्वत् अन्त्यः दकारः अपि अन्त्यः न स्यात्। अनन्त्ययोः तकारदकारयोः तदोः सः सौ इति विद्यते। अयं तदोः इति विद्यते किल, अयं तकारः त्यदादीनां तकारः स्यात्, त्यदादीनां दकारः स्यात्। एवं च त्यदादीनाम् अवयवीभूतस्य तकारस्य अनन्त्यस्य सकारः इति अर्थः। एवं च तद् इत्यत्र प्रथमतकारः विद्यते किल, सः त्यदादिषु अन्यतमः अस्ति तद्। एवं च तादृश तद् इत्यस्य अवयवः अस्ति अयं तकारः प्रथमतकारः। सः अन्त्यः नास्ति, अनन्त्यः, परत्र सु विद्यते इति कारणात् अत्र सत्वं कृतं। पश्यतु, अत्र तदोः सः इति सत्वं विधीयते आदेशः। तस्य साक्षात् स्थानी कः इत्युक्ते तदोः इति तकारः स्थानी, दकारः स्थानी। तत्र षष्ठी विद्यते। तत्र विद्यमानषष्ठी तावत् स्थानषष्ठी। त्यदादीनाम् इत्यत्र त्यदादीनाम् इति तावत् तत्र सः अवयवषष्ठी विद्यते। तर्हि त्यदादीनां मध्ये अन्यतमः यः शब्दः तस्य अवयवीभूतस्य तकारस्य इति विद्यते। त्यदादीनाम् इति विद्यते किल, तत्र त्यदादयः एव निर्दिष्टाः इति कारणात् त्यदादीनाम् अवयवीभूतस्य तकारस्य एव सत्वं भवति। अन्यस्य यस्य कस्यापि अवयवीभूतस्य तकारस्य सत्वं न भवति। अत एव अतिस्यः इति विद्यते। तत्र अतिस्यः त्यद् इति विद्यते किल, त्यद् इति शब्दः, तत्र तम् अतिक्रान्तः इत्यर्थे अतिस्यः इति रूपं भवति। अतित्यद्, त्यद् सु। इदानीं किं भवति, त्यदादीनाम् अह इति सूत्रेण दकारस्य अकारः, अति त्यद् दकारस्य अतीत्य सु पररूपम् अतीत्य सु विद्यते। इदानीं त्या विद्यते किल, सः त्यदादिषु अन्यतमः त्य, तस्य अवयवः प्रथमतकारः, सः अन्त्यः नास्ति। तस्य सत्वे कृते अतिस्य, सु विसर्गे कृते अतिस्यः इति रूपं भवति। अत्र कश्चन पृच्छति, इदानीं सु इति विद्यते, तदोः अनन्त्ययोः इत्युक्ते अनन्त्ययोः तकारदकारयोः सत्वम् इति किल सूत्रस्य अर्थः। अति इत्यत्र उपसर्ग अवयवीभूतः तकारः विद्यते किल, उपसर्गस्य अवयवीभूतः अति इत्यत्र तकारः, सोऽपि सूत्रे निर्दिष्टः अस्ति, तदोः इति निर्दिष्टः अस्ति। एवञ्च निर्दिश्यमानस्य आदेशः भवति इति कारणात् अति इत्यत्र विद्यमानस्य तकारस्यापि सत्वं भवतु नाम इति पृच्छति। तदानीं वदति, किं कारणं, निर्दिश्यमानत्वम् अस्ति, त्वया किमुक्तं निर्दिश्यमानस्य आदेशः इति, निर्दिश्यमानः एव किल इत्युक्ते न यः निर्दिश्यमानः तस्य अवयवीभूतस्य तकारस्य इत्येवम् अर्थः। एवं च अवयवषष्ठी यत्र विद्यते तत्रापि इयं परिभाषा प्रवर्तते। अतः किं भवति, अत्र त्यदादीनाम् अवयवीभूतस्य इत्येव अर्थः। एवं च अतिस्य इत्यत्र एतत् न भवति। उपसर्गतकारस्य न निर्दिश्यमानस्य युष्मदाद्यवयवमपर्यन्तस्यैव यूयादयः न तु अतियूयम् इत्यादौ सोपसर्ग अवयवमपर्यन्तस्य इति बोध्यम्। एवमेव तत्र यूयम् इत्यादावपि पादःपति इति सूत्रे षष्ठीस्थाने इति सूत्रे च भाष्ये स्पष्टा एषा इति एतावता समापयामि। तत्र युष्मदादिविषये अपि एवमेव इति अयमेव विषयः। श्रीगुरुभ्यो नमः।